विश्वं दर्पणदृश्यमाननगरी तुल्यं निजान्तर्गतं पश्यन्नात्मनि मायया बहिरिहोद्भूतं यथा निद्रया यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयम् तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये बीजस्यान्तरिवां कुरो जगदिदं प्राज्ञो निर्विकल्पं पुनः माया कल्पितदेशकालकलन वैचित्र्यछिद्रीकृतं माया विजृम्भयत्यपि महायोगी वयस्वेच्छया तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये यस्यैव स्फुरणं सदात्माकमसत्कल्पार्थकं भासते साक्षात् तत्त्वमसीति वेदवचसा यो बुद्धयात्याश्रिता यत्साक्षात्करणात् भवेन पुनरावृत्तिर्भवान् बोधितौ तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये माया देहं प्राणमपीन्द्रियाण्यपि बुद्धिं च शून्यं विदुः स्त्रीबालान्धजडोपमा स्वाहामिति भ्रान्ता भृशं वादिनः माया शक्तिविलासकल्पित महाव्यापप्रभाभास्वरम् तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये राहुग्रस्तादिवाकरेन्दुसदृशो माया समच्छादनात् सन्मात्रकरणोपसंहरणतो यो भूतु सुषुप्तु पुमान् रागस्वासिमति प्रबोधसमये या प्रत्यभिज्ञायते तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये इदं श्रीदक्षिणामूर्तये बाल्यादिष्वपि जाग्रदादिषु तथा सर्वास्वस्थास्वपि व्यावृत्तस्वनुवर्तमानमहमित्यन्तः स्फुरन्तं सदा आत्मानं प्रकटीकरोति भजतां यो मुद्रया भद्रया तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये विश्वं पश्यति कार्यकारणतया स्वस्वामि सम्बन्धतः शाचार्यतया तथैव पितृपुत्राद्यात्मानभेदतः स्वप्ने जागृति वाय एष पुरुषो माया परिभ्रामितः तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये भोरम्भास्यनलो निलोम्बर महन्नाथो हिमांशो पुमान् इत्याभात्य चराचरात्मकमिदं यः
यस्यैव मूर्त्याश्रकम् तस्मै श्री नान्या किञ्चन विद्यते विमृशताम् यस्मात् परस्माद् विभो तस्मै श्री गुरुमूर्तये नमः इदं श्री दक्षिणामूर्तये तस्मै श्री गुरुमूर्तये नमः इदं श्री दक्षिणामूर्तये तस्मै श्री गुरुमूर्तये नमः इदं श्री दक्षिणामूर्तये त्वमिति कृतमिदं यस्मादमुष्विं स्तवे येहं श्रवणात् तदर्थमननात् ध्यानार्थसङ्कीर्तनात् त्वमहाविभूतिसहितं याद्यैश्वरत्वं स्वतः सिद्ध्येतत् पुनरस्तदा परिणतं चैश्वर्यमव्याहतम्. Thank you all.